ओम नमो भगवते सर्वत्रैलोक्य प्रतिविशिष्टाय बुद्धाय ते नमः। तद्यथा शोधय शोधय विशोधय विशोधय असम समन्त अवभास स्फुरण गति गगन स्वभाव विशुद्धे अभिषिञ्चन्तु मां सर्व तथागता सुगत प्रवचनामृताभिषेकैः महामुद्रा मंत्रपदैः आहर आहर मम आयुष्यं धारणि शोधय शोधय विशोधय विशोधय गगन स्वभाव विशुद्धे उष्णीष विजय परिशुद्धे सहस्र रश्मि संचोदिते सर्व तथागतावलोकिनी षट्पारमिता परिपूरणी सर्व तथागत माते दश भूमि प्रतिष्ठिते सर्व तथागत हृदयाधिष्ठानाधिष्ठिते मुद्रे मुद्रे महामुद्रे वज्रकाय संघत परिशुद्धे सर्वकर्मावरण विशुद्धे प्रतिनिवर्तय मम आयुर्विशुद्धे सर्व तथागत समयाधिष्ठानाधिष्ठिते। ओम मुनि मुनि महामुनि विमुनि विमुनि महाविमुनि मति मति महामति ममति सुमति तथता भूत कोटि परिशुद्धे विस्फुट बुद्धि शुद्धे हे जय जय विजय विजय स्मर स्मर स्फर स्फर स्फारय स्फारय सर्वबुद्धाधिष्ठानाधिष्ठिते शुद्धे शुद्धे बुद्धे बुद्धे वज्रे वज्रे महावज्रे सुवज्रे वज्रगर्भे जय गर्भे विजय गर्भे वज्रज्वाला गर्भे वज्रोद्भवे वज्र संभवे वज्रे वज्रिणि वज्रं भवतु मम शरीरं सर्वसत्त्वानां च काय परिशुद्धिर्भवतु मे सदा सर्वगति परिशुद्धिश्च सर्वतथागताश्च मां समाश्वासयन्तु। बुद्धय बुद्धय सिद्ध्य सिद्ध्य बोधय बोधय विबोधय विबोधय मोचय मोचय विमोचय विमोचय शोधय शोधय विशोधय विशोधय समन्तान् मोचय मोचय समन्त रश्मि परिशुद्धे सर्वतथागत हृदयाधिष्ठानाधिष्ठिते मुद्रे मुद्रे महामुद्रे महामुद्रा मंत्र पदैः स्वाहा। ओम भ्रूम स्वाहा ओम अमृतायुर्ददे स्वाहा ओम आह ह्रूं ह्रां ह्रीं अम अह रक्ष रक्ष माम सर्वसत्वांश्च स्वाहा। धन्यवाद गुरुजी।